हरि ओम शुभ संध्या नमस्कारः मित्राणि अहं गणेशः BSSK केवञ्चरि यूट्यूब चैनल पक्षतः स्वागतं करोमि। मित्राणि अद्यतन प्रसङ्गः अस्ति वैदिकः सूक्तयः। वैदिकः सूक्तयः इतः एव प्रायः प्रश्नाः संस्कृत प्रतियोगिता परीक्षायां समागताः भवन्ति। बीएड भवतु एमए भवतु एमफिल भवतु नेट भवतु अथवा पीएचडी भवतु इतः एव प्रायः प्रश्नाः समागताः भवन्ति वैदिकसूक्तात्। तर्हि केन प्रकारेण कीदृशः प्रश्नाः एव भवन्ति इतः आगच्छन्तु जानीमः। प्रश्न एवं रूपेण अपि आगच्छति। अग्निसूक्ते ऋषिः कः अस्ति? अग्निसूक्ते ऋषिः कः अस्ति? तथैव देवता का अस्ति? अग्निसूक्ते देवता का अस्ति? पुनः अपि प्रश्नः भवति अग्निसूक्तं कस्मिन् छन्दसि रचिता अस्ति? अग्निसूक्तं कस्मिन् छन्दसि रचिता अस्ति? तथैव प्रश्नः अपि भवति अग्निसूक्ते कति मन्त्राः सन्ति? अग्निसूक्ते कति मन्त्राः सन्ति? एवं रूपेण जे मुख्य सूक्तयः सन्ति वेदे ततः एव प्रश्नः अनेन प्रकारेण भवति। तर्हि आगच्छन्तु सम्यक्तया अध्ययनं कुर्मः। मित्राणि अहं निवेदयामि भवन्तः यदि मम यूट्यूब BSSK केवञ्चरि यूट्यूब चैनल इदानीं सब्स्क्राइब न कृतवन्तः तर्हि अवश्यमेव सब्स्क्राइब कुर्वन्तु यतः हि मम उत्साहः वृद्धिर्भविष्यति। इतोपि उत्तरोत्तरम् अहं प्रसङ्गं नीत्वा आगच्छामि। तर्हि आगच्छन्तु अद्यतन प्रसङ्गः यः अस्ति वैदिकसूक्तयः विषये प्रथमः अग्निसूक्त विषये चर्चां करिष्यामः। तर्हि पश्यन्तु अग्निसूक्तः। अग्निसूक्त अस्य ऋग्वेदस्य 1.1 क्रम अस्ति। मंत्रक्रम ऋग्वेदस्य 1.1 प्रथम मंडलस्य प्रथम सूक्तः अस्ति। मनसि स्थापयन्तु ऋग्वेदस्य प्रथम सूक्तः अस्ति अग्निसूक्तः 1.1। ऋषि कः अस्ति? अत्र ऋषि अस्ति विश्वामित्रः। विश्वामित्रः ऋषि अस्ति। तथैव पश्यन्तु अग्निसूक्ते ऋषि अपि मधुछन्द ऋषि। विश्वामित्र अत्रैव पश्यन्तु मधुछन्द मधुछन्द ऋषि। अग्निसूक्ते तु ऋषि मधुछन्द। विश्वामित्र विषये मम संशयः अस्ति। मधुछन्द एव समीचीनम् उत्तरम् अत्रैव नास्ति। तर्हि लिखन्तु करेक्शन् कृत्वा। अहं तु सम्यक्तया न दृष्टवान्, केवलं फोटो क्लिक् कृत्वा एव आनीतवान्। अतः अग्निसूक्ते अग्निसूक्तस्य ऋषि अस्ति मधुछन्द। विश्वामित्र मा लिखन्तु अग्निसूक्तस्य ऋषि मधुछन्द। तदेव देवता का अस्ति? देवता स्त्रीलिंग। देवता का अस्ति? देवता अग्नि अस्ति। यस्य सूक्त सर्वस्मिन् सूक्ते यस्य सूक्ते यदि वयं वरुण सूक्तं पश्यामः तत्रैव देवता भवति वरुणः। तदेव अग्निसूक्ते देवता अग्नि। सूर्य सूक्ते देवता सूर्य। स्वयमेव देवता भवति। अतः केवल ऋषयः तु भिन्ना भिन्ना सन्ति। प्रथम तु ऋग्वेदस्य प्रथम सूक्त अग्निसूक्त 1.1 क्रम 1.1 प्रथम मंडलस्य ऋषि अस्ति मधुछन्द, देवता अस्ति अग्नि। छन्द यदि पश्यामः गायत्री छन्दसि रचितम् अस्ति। अग्निसूक्तं कस्मिन् छन्दसि रचिता अस्ति? गायत्री छन्दसि रचिता अस्ति। तथैव मंत्र संख्या यदि पश्यामः प्रश्नः कीदृशः आगच्छति? अग्निसूक्ते कति मंत्राः सन्ति? अग्निसूक्ते 9 मंत्राः सन्ति। 9 मंत्राः। पुनः पश्यामः अनन्तरं वरुणसूक्तः। वरुणसूक्त ऋग्वेदस्य प्रथम मंडलस्य 1.25 क्रमः। ऋग् 1.25 अस्य क्रमाङ्कः अपि अस्य मंत्रक्रमाङ्कः अपि मनसि स्थापनीयम्। वरुणसूक्तस्य क्रमः अस्ति 1.25।
अत्र ऋषि कः अस्ति इत्युक्ते ऋषि अस्ति सुनोसेपः। ऋषि कः अस्ति सुनोसेपः। ऋषि सुनोसेपः। वरुणसूक्ते ऋषि कः सुनोसेपः। देवता कः अस्ति देवता कः अस्ति इत्युक्ते अत्र वरुणसूक्ते स्वयमेव वरुणः देवता अस्ति। कस्मिन् छन्दसि वरुणसूक्तं रचितमस्ति? छन्दः अस्ति गायत्री छन्दः। मंत्र संख्या कति? तर्हि मंत्र संख्या वरुणसूक्तस्य 21 तथैव पश्यामः। अनन्तरं सूर्यसूक्तं। सूर्यसूक्तस्य मंत्र क्रमाङ्कः कः अस्ति? 1 पॉइंट ऋक् 1.115। तर्हि ऋग्वेदस्य प्रथममण्डलस्य 115 सूक्तः अस्ति सूर्यसूक्त। ऋग्वेदस्य प्रथममण्डलस्य 115 सूक्तः अस्ति सूर्यसूक्त। अत्र ऋषि कः अस्ति? सूर्यसूक्ते ऋषि कः अस्ति? ऋषि कुश्चः। ऋषि कः अस्ति? कुश्चः। सूर्यसूक्ते देवता कः अस्ति? देवता स्वयमेव सूर्यः। सूर्यसूक्त कस्मिन् छन्दसि रचिता अस्ति? तर्हि त्रिष्टुप् छन्दसि। सूर्यसूक्त त्रिष्टुप् छन्दसि रचिता अस्ति। तथैव सूर्यसूक्ते कति मन्त्राः सन्ति? सूर्यसूक्ते कति मन्त्राः सन्ति? 6 मन्त्राः सन्ति। सूर्यसूक्ते 6 मन्त्राः सन्ति। तथैव इन्द्रसूक्तं पश्यामः। इन्द्रसूक्तं ऋक् 2.12 अर्थात ऋग्वेदस्य द्वितीय मंडलस्य 12तम सूक्तः अस्ति इन्द्रसूक्त। 2.12 मंत्र क्रमाङ्कः अस्ति ऋग्वेदस्य द्वितीय मंडलस्य सूक्तम् अस्ति इन्द्रसूक्त। तर्हि इन्द्रसूक्तस्य ऋषि कः? इन्द्रसूक्तस्य ऋषि अस्ति गृश्चमदः। इन्द्रसूक्तस्य ऋषि अस्ति गृश्चमदः। देवता कः अस्ति? इन्द्रसूक्ते देवता कः अस्ति? देवता अस्ति इन्द्रः। देवता इन्द्रसूक्ते स्वयमेव इन्द्रः। कस्मिन् छन्दसि रचितमस्ति इन्द्रसूक्तं? तर्हि त्रिष्टुप् छन्दसि। कति मन्त्राः विद्यन्ते इन्द्रसूक्ते? तर्हि 15 मन्त्राः सन्ति। अनन्तरं गच्छामः उषःसूक्तः। उषःसूक्तः तु ऋक् 3.61 नाम ऋग्वेदस्य तृतीय मंडलस्य 61तम सूक्तः अस्ति उषःसूक्तः। ऋग्वेदस्य तृतीय मंडलस्य 61तम सूक्तः। अत्र उषःसूक्तेः ऋषिः कः अस्ति? विश्वामित्रः। विश्वामित्र ऋषि अस्ति। तथैव देवता कः अस्ति? स्वयमेव उषः अस्ति। कस्मिन् छन्दसि रचिता अस्ति उषःसूक्त? तर्हि त्रिष्टुप् छन्दसि। त्रिष्टुप् छन्दसि। उषःसूक्ते कति मन्त्राः सन्ति? 7 मन्त्राः, 7 मन्त्राः सन्ति उषःसूक्ते। सर्वमेव मनसि स्थापयन्तु। स एव प्रश्नं करोति उषःसूक्तेः ऋषि कः अस्ति अथवा देवता कः अस्ति? छन्दः किम् अस्ति? कस्मिन् छन्दसि रचिता अस्ति? मंत्रसंख्या कति सन्ति? एवं प्रश्नः समागताः भवन्ति। सर्वत्र सर्वस्मिन् परीक्षायामेव संस्कृत प्रतियोगिता परीक्षाया इत्युक्ते इतः एव प्रश्नाः भवन्ति। तदेव पर्जन्य सूक्तः 5.83 ऋग्वेदस्य पंचम मंडलस्य 83तम सूक्तः अस्ति पर्जन्य सूक्तः। ऋषि अत्र अत्रि ऋषि अस्ति। पर्जन्य सूक्ते ऋषि अत्रि। देवता पर्जन्य स्वयमेव पर्जन्य। कस्मिन् छन्दसि इत्युक्ते त्रिष्टुप् छन्दसि। मंत्र संख्या अस्ति 10।
पर्जन्यसूक्ते दशमन्त्राः सन्ति। अनन्तरं गच्छामः पुरुषसूक्तः। पुरुषसूक्तस्य क्रमाङ्कः अस्ति, मन्त्रक्रमाङ्कः तु रूप 10.90। ऋक् वेदर दशम मंडल, ऋक् वेदस्य दशम मंडलस्य 90तम सूक्तः अस्ति पुरुषसूक्तः 10.90। पुरुषसूक्तस्य मंत्र क्रमाङ्कः अस्ति ऋक् 10.90। पुरुषसूक्ते ऋषि कः? प्रायः प्रश्नः आगच्छति। नारायण ऋषिः। पुरुषसूक्ते ऋषि अस्ति नारायण। पुरुषसूक्ते देवता का अस्ति? देवता स्वयमेव पुरुषः। कस्मिन् छन्दसि रचितमस्ति इत्युक्ते पुरुषसूक्तः अनुष्टुप् छन्दसि रचितमस्ति। पुरुषसूक्ते कति मन्त्राः सन्ति? अरे 16 मन्त्राः, 16 मन्त्राः सन्ति पुरुषसूक्तम्। अनन्तरम् आगच्छति हिरण्यगर्भः सूक्तः। हिरण्यगर्भः सूक्तः ऋक् 10.121। ऋग्वेदस्य दशम मण्डलस्य 121 सूक्तः अस्ति हिरण्यगर्भ सूक्तः। अत्र ऋषिः कः? हिरण्यगर्भ सूक्ते ऋषि कः? हिरण्यगर्भः ऋषि अस्ति। देवता का अत्र देवता तो भिन्न, देवता संज्ञक प्रजापति। हिरण्यगर्भ सूक्ते देवता का प्रजापति। कस्मिन् छन्दसि रचितमस्ति हिरण्यगर्भ सूक्तः इत्युक्ते त्रिष्टुप् छन्दसि रचितः अस्ति। हिरण्यगर्भ सूक्ते कति मन्त्राः विद्यन्ते? 10 मन्त्राः विद्यन्ते। 10 मन्त्राः विद्यन्ते हिरण्यगर्भः सूक्ते। अनन्तरं गच्छामः। आगच्छति नासदीय सूक्तः। नासदीय सूक्ते नासदीय सूक्तस्य मन्त्रक्रमाङ्कः कः? ऋक् 10.129। ऋग्वेदस्य दशम मण्डलस्य 129तम सूक्तः अस्ति नासदीय सूक्तः। अत्र ऋषि अस्ति, परमेष्टि ऋषि। ऋषि कः? ऋषिः परमेष्टि, परमेष्टि प्रजापति। तदेव देवता का भावभृत, देवता भावभृत। छन्दः, छन्द त्रिष्टुप्। मंत्र संख्या नासदीय सूक्तस्य मंत्र संख्या 7 मंत्राः सन्ति। नासदीय सूक्ते कति मंत्राः सन्ति? 7 मंत्राः सन्ति। इदानीं गच्छामः दशक्रमाङ्क शिव संकल्प सूक्तं तु शुक्लयजुर्वेदस्य महत्वपूर्णं सूक्तं। 6 मंत्राः सन्ति तत्र। तन्मे मन शिव संकल्पमस्तु। एवं 6 मंत्राः सन्ति। प्रायः संस्कृत वाग्मये, वैदिक वाग्मये शिव संकल्प सूक्तस्य 6 मंत्राणां स्थानं तु स्वतन्त्रमेव। अतः मनसि स्थापयन्तु। शुक्लयजुर्वेदस्य 34तम अध्याय 6 मंत्राः सन्ति तत्र शिव संकल्प सूक्तम्। तर्हि शिव संकल्प सूक्तस्य क्रमः किम् अस्ति? शुक्लयजुर्वेदस्य 34तम सूक्त अध्यायस्य, शुक्लयजुर्वेदस्य 34तम अध्यायस्य 1तः आरभ्य 6 पर्यन्तं तु शिव संकल्प सूक्तम्। शिव संकल्प सूक्ते ऋषि कः? ऋषि कः? शिव संकल्प सूक्ते ऋषि याज्ञवल्क्य। ऋषि कः? शिव संकल्प सूक्ते याज्ञवल्क्यः। तत्र देवता का? देवता मनः। शिव संकल्प सूक्ते देवता मनः। कस्मिन् छन्दसि रचितमस्ति? शिव संकल्प सूक्तं कस्मिन् छन्दसि रचितः अस्ति? त्रिष्टुप् छन्दसि। अत्र शिव संकल्प सूक्ते कति मंत्राः सन्ति? प्रायः प्रश्नः आगच्छति। 6 मंत्राः। तत्र देवता मनः
ऋषि याज्ञवल्क्य। अनन्तरं गच्छामः शुक्ल यजुर्वेदस्य सूक्ति अन्य एकः अस्ति प्रजापति सूक्त। 11 पश्यन्तु प्रजापति सूक्त शुक्ल यजुर्वेदस्य 23 तम अध्यायस्य 1.5 क्रमाङ्कः अस्ति। शुक्ल यजुर्वेदस्य 23 तम अध्यायस्य 1.5 तम सूक्तः अस्ति प्रजापति सूक्त। प्रजापति सूक्तः प्रजापति सूक्त। अत्र ऋषि कः? प्रजापति सूक्ते ऋषि कः? प्रजापति सूक्ते ऋषि स्वयंभू ब्रह्मा ऋषि अस्ति। तथैव प्रजापति सूक्ते देवता का? देवता आत्मा। प्रजापति सूक्ते कूल मंत्र संख्या सन्ति। कूल मंत्र संख्या टोटल मंत्र संख्या सन्ति 5 प्रजापति सूक्ते। अनन्तरं गच्छामः अथर्ववेदं प्रति। राष्ट्र अभिवर्धन सूक्त महत्वपूर्णं सूक्तमस्ति अथर्ववेदस्य। राष्ट्र अभिवर्धन सूक्त अथर्ववेदस्य मंत्र क्रमाङ्कः अस्ति 1.29 अथर्ववेदस्य 1.29 तम सूक्तः वर्तते राष्ट्र अभिवर्धन सूक्तः। अथर्ववेदस्य महत्वपूर्ण सूक्तमस्ति। अत्र राष्ट्र अभिवर्धन सूक्ते ऋषि वसिष्ठः अस्ति। ऋषि कः? राष्ट्र अभिवर्धन सूक्ते अथर्ववेदस्य वसिष्ठः। देवता का? देवता का अभिवर्तमणि। राष्ट्र अभिवर्धन सूक्ते देवता अभिवर्तमणि कस्मिन् छन्दसि रचितमस्ति? अनुष्टुप् छन्दसि। अनुष्टुप् छन्दसि राष्ट्र अभिवर्धन सूक्तम् अनुष्टुप् छन्दसि रचितमस्ति। कति मन्त्राः सन्ति? 6 मन्त्राः सन्ति। राष्ट्र अभिवर्धन सूक्तस्य मंत्र संख्या 6। तदेव कालसूक्तः अन्य एकः सूक्तः अस्ति कालसूक्तः। अथर्ववेदस्य 10.53 सूक्तः अस्ति कालसूक्तः। अत्र कालसूक्तस्य ऋषि अस्ति भृगु। कालसूक्तस्य ऋषि अस्ति भृगु। कालसूक्तस्य देवता का? कालसूक्तस्य देवता कालः। कालसूक्ते कति मन्त्राः सन्ति? कालसूक्ते 10 मन्त्राः सन्ति। कालसूक्ते 10 मन्त्राः सन्ति। अनन्तरं गच्छामः पृथिवी सूक्तम्। पृथिवी सूक्तम् अथर्ववेदस्य 12.1 अथर्ववेदस्य 12.1 तम स्थाने लभ्यते पृथिवी सूक्तम्। पृथिवी सूक्तम् तो पृथिवी सूक्ते ऋषिः कः? ऋषि पृथिवी सूक्ते अस्ति अथर्वा। अथर्वा ऋषि पृथिवी सूक्तस्य ऋषि अस्ति अथर्वा। तदेव देवता अस्ति पृथ्वी देवता अस्ति पृथ्वी। मंत्र संख्या अस्ति 63। पृथ्वी सूक्ते कति मंत्राः सन्ति? 63। अथर्ववेदस्य अन्य एकः प्रमुखः सूक्तः अयम्। इदानीं पश्यामः प्रमुख संवाद सूक्तः 4 सन्ति। प्रमुख मुख्यतेन एतेषामपि महत्वपूर्णं स्थानमस्ति वैदिक साहित्य वाङ्मये। विश्वामित्र नदी संवाद सूक्त भवतु, शर्मापाणि संवाद सूक्त भवतु, पुनः पुरूरवा उर्वशी संवाद सूक्त भवतु, अन्य एकः अस्ति किं पृथिवी सूक्तम् अथवा अत्रैव आगच्छन्तु यमावमी संवाद सूक्त भवतु, पुरूरवा उर्वशी संवाद सूक्त भवतु, शर्मापाणि। एतेषां तु संवाद सूक्तानां मध्ये तु वैदिक वाङ्मये वैदिक संस्कृत साहित्ये एतेषां महत्वपूर्णं स्थानम् अस्ति। यतोहि
संस्कृतस्य संस्कृत वाङ्मयस्य वैदिक वाङ्मयस्य रचकः भवति। अतः आगच्छन्तु ये तु प्रमुखः सूक्तयः सन्ति, संवादसूक्तयः सन्ति, तान् वयं पश्यामः। तर्हि चत्वारः प्रमुखः सूक्तयः सन्ति संवादसूक्त। इतः पूर्वं तु वयं सूक्तयोः विषये चर्चां कृतवन्तः। इदानीं प्रमुख संवादसूक्त। तर्हि आगच्छन्तु। प्रथम आगच्छति विश्वामित्र नदी संवाद सूक्त। प्रथम विश्वामित्र नदी संवाद सूक्त। अस्य मंत्र क्रमांकः ऋग्वेदस्य तृतीय मंडलस्य 33तम सूक्तः। 33तमे स्थाने तृतीय मंडलस्य विश्वामित्र नदी संवाद सूक्त अस्ति। एवं प्रश्नः भवति कदा कदा विश्वामित्र नदी संवाद सूक्त ऋग्वेदस्य कस्मिन् अध्याये कस्मिन् मंडल वर्तते तत् तृतीय मंडलस्य 33तम सूक्ते विश्वामित्र नदी संवाद सूक्त वर्तते। एतत् अपि मनसि स्थापयन्तु, परीक्षायां कदा कदा आगच्छति इतः। अरे किं भवति पश्यामः। तर्हि विश्वामित्र नदी संवाद सूक्ते कति मंत्राः सन्ति? विश्वामित्र नदी संवाद सूक्ते तु 13 मंत्राः सन्ति। 13 मंत्राः सन्ति। तत्र पश्यन्तु किं समस्या दृश्यते। यद्वा तद् भवतु, टेक्निकल समस्या अस्ति। तर्हि एवमेव एरो मार्क् कृत्वा एव पठिष्यामः। विश्वामित्र नदी संवाद सूक्ते कति मंत्राः सन्ति? 13 मंत्राः। कस्मिन् छन्दसि रचितः अस्ति? त्रिष्टुप् छन्दसि। त्रिष्टुप् छन्दसि। ऋषि कः अस्ति? विश्वामित्र ऋषि अस्ति। विश्वामित्र नदी संवाद सूक्ते ऋषि कः? विश्वामित्र। ऋषि का नदियां दो नद्यौ स्तः। तत्र प्रश्न एव समागता भवति विश्वामित्र नदी संवाद सूक्ते को दो नद्यौ स्तः इति। तर्हि विपाट सूत्रादि, एक विपाट सूत्रादि दो नद्यौ स्तः विश्वामित्र नदी संवाद सूक्ते। स्वयमेव विश्वामित्रः ऋषि अस्ति। विश्वामित्र प्लस नदी संवाद सूक्तम् ऋग्वेदस्य तृतीय मंडलस्य 33तम सूक्ते वर्तते। तथैव द्वि अस्ति यम यमी संवाद सूक्त। यमी संवाद सूक्त युड़वा भाई बहन की प्रेम गाथा जद्वा तद्भवतु प्रसंगं प्रति आगच्छामः। यमा यमी संवाद सूक्त ऋग्वेदस्य 10 मंडलस्य ऋग्वेदस्य 10 मंडलस्य 10 सूक्तः अस्ति यमा यमी जमा जमी यमा यमी संवाद सूक्त। अत्र ऋषि कः अस्ति? ऋषि अस्ति यमः। ऋषि कः अस्ति? यमी। कस्मिन् छन्दसि रचितमस्ति? त्रिष्टुप् छन्दसि। त्रिष्टुप् छन्दसि रचितम् अस्ति। यमा यमी संवाद सूक्ते कुल मंत्र संख्या कति अस्ति? 14। तर्हि यमा यमी संवाद सूक्त ऋग्वेदस्य 10 मंडलस्य 10 सूक्तः अस्ति। तत्र छन्दः अस्ति त्रिष्टुप्, कुल मंत्र संख्या 14, ऋषि अस्ति यम, ऋषिका अस्ति यमी। तथैव 3 अस्ति पुरूरवा संवाद सूक्त ऋग्वेदस्य 10 मंडलस्य 95तम सूक्तः वर्तते। पुरूरवा संवाद सूक्त। पुरूरवा
अस्ति एकः साधारण राजः दिव्य मानव मानव शरीरधारी राजा अस्ति। उर्वशी अस्ति स्वर्गीय अप्सरा। उभयोर्मध्ये प्रेम भवति। पुनः उर्वशी राजा पुरूरवां त्यक्त्वा एव पुनः स्वर्गं गच्छति। पुरूरवा विलापं करोति। प्रसंगः सुन्दरतया ऋग्वेदस्य दशममण्डलस्य 95तम सूक्ते अयं विषयः तत्रैव लभ्यते, वर्णितमस्ति। सुन्दरतया पठन्तु कदा समयः अस्ति चेत्। प्रायः पुरूरवा उर्वशी संवाद सूक्तः एव संस्कृत वाङ्मये, वैदिक वाङ्मये अत्यन्त उच्च स्थानं लभ्यते, प्राप्यते। अतः पुरूरवा उर्वशी संवाद सूक्त स्नातक +3 मध्ये अस्ति। पुनः नेट सिलेबस मध्ये अस्ति, बीएड सिलेबस मध्ये अस्ति पुरूरवा उर्वशी संवाद सूक्तस्य। अतः पश्यन्तु, अवश्यमेव पश्यन्तु, अवश्यमेव पठन्तु पुरूरवा उर्वशी संवाद सूक्त। अत्र ऋषि अस्ति पुरूरवा, ऋषिका अस्ति उर्वशी, कुलमन्त्र संख्या अस्ति 18, छन्दः अस्ति त्रिष्टुप् छन्दः। पुरूरवा उर्वशी संवाद सूक्त ऋग्वेदस्य दशममण्डलस्य 95तमः सूक्तः। अनन्तरं गच्छामः सरमपणि। सरमपणि, सरमा अस्ति इन्द्रस्य एव दूतः अस्ति। कुत्री अस्ति? दूतः अस्ति। पणि चोराः भवन्ति, ते तु एवः दुष्टजनाः सन्ति। एतस्य अपि नेट सिलेबस मध्ये अस्ति, अवश्यमेव पठन्तु। बीएड परीक्षायाम् अपि आगच्छति। प्राय संस्कृत प्रतियोगिता परीक्षायाम् इतः एव प्रश्नाः समागताः भवन्ति। अतः सरमापणि संवाद सूक्तम् अवश्यमेव पठन्तु। सरमापणिः ऋग्वेदस्य दशममण्डलस्य 108तमः सूक्तः अस्ति। 108तमः सूक्तम् अस्ति। अत्र ऋषि पणि अस्ति, ऋषिका सरमा अस्ति। ऋषि सरमपणि संवाद सूक्ते कः अस्ति? ऋषि अस्ति, पणि अस्ति, ऋषिका का अस्ति? सरमा अस्ति। छन्दः, छन्दः त्रिष्टुप् छन्दः। कुलमन्त्र संख्या 11। कुलमन्त्र संख्या 11। सरमपणि संवाद सूक्ते कति मन्त्राः सन्ति? 11 मन्त्राः सन्ति। मित्राणि, यदि एतत् प्रसंग मम उपस्थापनं भवन्तः समुचितम् अनुभवन्ति, भवतां सहयोगेन आगमिष्यति इति चिन्तयन्ति, तर्हि अवश्यमेव चैनल लाइक, शेयर, सब्सक्राइब कुर्वन्तु। मित्राणां समीपे अपि प्रेषयन्तु, यतो हि संस्कृतस्य धारा सर्वत्र एव प्रवाहिता भविष्यति। मम उपस्थापनस्य, मम श्रमस्य अपि लाभ मम कृते एव लभ्यते इति अहम् अनुभवामि। अस्तु, अद्यतन प्रसंग एतावत् पर्यन्तं भवतु। अग्रे एकं नूतनम् अंशं स्वीकृत्य आगच्छामि। तावत् पर्यन्तं विरमामि। धन्यवादः। जयतु संस्कृतं, जयतु भारतं। वन्दे संस्कृतं मातरं। जय जगन्नाथ।